विश्वामित्रवृत्तम् ओम तस्कृतद्वचनं श्रुत्वा विश्वामित्रस्य धीमतः रोमा महातेजा शतानन्दो महातपः गौतमस्य सुतो ज्येष्ठस्तपसा ज्योतितप्रभः संदर्शनादेव परं विस्मयमागतः षण्डौ सम्प्रेक्ष्य सुखासीनो नृपात्मजो शतानन्दो श्रेष्ठं विश्वामित्रमथा ब्रवीत् शार्दूल मम माता यशस्विनी राजपुत्राय तपो दीर्घमुपागतः रामे महातेजो मम माता यशस्विनी मन्यैरुपाहरत् पूजां पूजार्हे सर्वदेहिनः रामाय कथितं यथावृत्तं पुरातनं मम मातुर्महातेजो देवेन दृष्टिता कौशिकभद्रन्ते गुरुणा मम सङ्गता मम श्रेष्ठ राम संदर्शनादितः गुरुणा पूजितः कुशिकात्मजा महातेजः पूजां प्राप्तो महात्मनः मनसा गुरुर्मे कुशिकात्मजा गतेन रामेण प्रयतेन अभिवादितः रामचन्द्रस्य विश्वामित्रो महामुनिः प्रतिभाषितानं वाक्यज्ञो वाक्यकोविदम् नातिक्रान्तं मुनिश्रेष्ठ यत्कर्तव्यं कृतं मया संगतामिना पत्नी भार्गवेणेव गायिका रामचन्द्रस्य विश्वामित्रस्य धीमतः रामो महातेजा रामं वचनमब्रवीत् श्रेष्ठ दृष्ट्या प्राप्तोऽसि राघव विश्वामित्रं पुरस्कृत्य महर्षिमपराजितम् अचिन्त्य कर्मा तपसा ब्रह्मर्षिरतुलप्रभः महातेजा वेत्स्येनं परमाङ्गतिम् धन्यतरो रामत्वतोऽन्यो भुवि कश्चन गोप्ता कुशकपुत्रस्ते येन तत्त्वं महत्तपः विधास्यामि कौशिकस्य महात्मनः यथा वृत्तं तन्मे निगततः शृणु राजा श्रीदेशधर्मात्मा दीर्घकालमरिन्दवः कृतविद्यश्च प्रजानां च हिते रतः पश्चासीत् कुशो नाम महीपतिः कुशश्च पुत्रो बलवान् कुशशास्त्रार्मिकः कुशशास्त्रस्वासीत् गाधिरित्येव विश्रुतः गाढे पुत्रो महातेजा विश्वामित्रो महामुनिः विश्वामित्रो महातेजा पालयामास मेदिनी बहुवर्षसहस्राणि राजा राज्यमकारयत् राजतु महातेजा योजयित्वा वरूथिनी क्षौहिणी परिवृतः परिचक्राम मेदिनी राष्ट्राणि सरितश्चतभागिनी आश्रमान् क्रमशो रामचरन्नारगामः समाकुलम् नानाभगवताङ्गीर्णं सिद्धजानसेवितं देवदानवगन्धर्वैः किन्नरैरुपशोभितं दशरान्तरिकाङ्गीर्णं द्विजसङ्घनिषेवितं ब्रह्मर्षिगणसङ्कीर्णं देवर्षिगणसेवितं तपश्चन संसिद्धैर्निकल्पे महात्मभिः भक्षैर्वायुभक्षैश्च शीर्णपर्णाशनैस्तथा फलमूलासनैर्दन्तैर्जोषितैः जितेन्द्रियैः ऋषिभिराखिल्यैश्च बहोपरायणैः अन्यैर्वैखानसैश्चैव समन्तादुपशोभितं वसिष्ठस्याश्रमपदं ब्रह्मलोकमिवापरं ददर्शजेतां श्रेष्ठ विश्वामित्रो महाबलः श्रीमद्रामायणे बालकाण्डे एकपञ्चाशत् सर्गः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापं पुण्यं वेदैषु संविदं पठेद् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द 50 सर्गः वसिष्ठस्यातिथ्यम् ॐ तन्दृष्ट्वा परमप्रीतो विश्वामित्रो महाबलः विशिष्टं जयतां वरं स्वागतं तव चेत्युक्तो वसिष्ठेन महात्मना सञ्चास्य भगवान् वसिष्ठो व्याजदेशः उपविष्टाय च तदा विश्वामित्राय धीमते धान्याय मुनिवरः फलमूलान् युपाहरत् पूजां वसिष्ठाद्राजसत्तमः अग्निहोत्र शिष्येषु कुशलं पर्यपृच्छत् महातेजा वनस्पतिगणे तथा सर्वत्र कुशलं प्राह वसिष्ठो राजसत्तमः सुखोपविष्टं राजानं विश्वामित्रं महातपः प्रच्छजपतां श्रेष्ठो वसिष्ठो ब्राह्मणस्तः चित्ते कुशलं राजन् कच्चित् धर्मेण रञ्जयन् राजपालसेवेन राजभृत्येन धार्मिकः कच्चित् सम्प्रता भृत्याः कच्चित् तिष्ठन्ति शासने कच्चित्ते विजिताः सर्वे रिपभोरिपवसूदनः कुशलन्तेन व्याघ्रपुत्रपौत्रे तवानघः सर्वत्र कुशलं राजा वसिष्ठं प्रत्युदाहरत् विश्वामित्रो महातेजा वसिष्ठं विनयान्वितः भूसुचिरं कालं धर्मिष्ठोताः कथाः शुभाः तदा परमया युक्तो एतां तौ परस्परं ततो वसिष्ठो भगवान् कथान्ते रघुनन्दनः विश्वामित्रं वाक्यमुवाच प्रहसन्निव आदित्यं कर्तुमिच्छामि बलस्यास्य महाबला चैव प्रमेयस्य यथार्हं सप्रतीक्षणे सत्क्रियान्तु भवानेतां प्रतीक्षतु वयोद्यता अजं स्वमतिः श्रेष्ठः पूजनीयः प्रयत्नतः वसिष्ठेन विश्वामित्रो महामतिः राजा पूजावाक्येन मे त्वया फलमूलेन भगवन् विद्यते यत्तवाश्रमे वाक्येन आचमनीयेन भगवद्दर्शनेन च महाप्राज्ञपूजार्हेण सुपूजितः कविष्यामि नमस्तेऽस्तु मैत्रेणेक्षस्व चक्षुषा एवं ब्रवन्तं राजानं वसिष्ठः पुनरेव हि यमन्त्रयत धर्मात्मा पुनः पुनरुदारधि बाणविद्येव गाधेयो वसिष्ठं प्रत्युवाचः तथा प्रियं भगवतस्तथास्तु मुनिसत्तमः एवमुक्तो महातेजा वसिष्ठो जपतां वरः अजोहावत ततः प्रीता कल्माषेन्धूतकल्मषः ये हि शबले क्षिप्रं शृणु चापि वचो परस्यास्य राजर्षेः कर्तुं व्यवसितोऽस्म्यः भोजनेन महार्हेण सत्कारं विधत्समये यथा कामं षड्रसेष्वभिपूजितं सर्वं कामधुक्षिप्रभिवर्षकृते मम सेनानेन पानेन लेह्यचोष्येन संयुतं नानानिचयं सर्वं सृजस्व शबले त्वरा श्रीमद्रामायणे बालकाण्डे 50 सर्गः ॐ आपदापहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्
ओम श्रीराम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीराम ओम अथ त्रिपञ्चाशः सर्गः शबलानुष्क्रियः ओम एव मुक्तावशिष्ठेन शबलः यस्य प्रभेप्सितं शान्मधूंस्तथालाजान् मयिरेयांश्च परानवा च महार्हाणि भक्ष्यांश्चोच्चाच्चंसांस्तथा नाढ्यस्योदरस्यात्मराशयतोपवाः पुष्पाण्यन्नानि सूपास्तथैकुल्यास्तथैव च नानास्वादरसानान् च षाडवानान् तथैव च भाजनानि सुपर्णा गौडानि च सहस्रशः समासीत् सुसन्तुष्टं हृष्टपुष्टजनायुतं विश्वामित्रस्य राजर्षि हृष्टपुष्टस्तदा भवतः राजा ब्राह्मण पुरोहितः सामात्यो मन्त्रिसहितः सभृत्यः पूजितस्तदा परमहर्षेण श्रेष्ठमिदमब्रवीत् पूजितो हन्तया ब्रह्मन् पूजार्हेण सुसत्कृतः श्रुतामभिधास्यामि वाक्यं वाक्यविशारदः सहस्रेण दीयतां शबलामा रत्नं हि भवन्नेत्र रत्नहारी च पार्थिवः शबलां देहि मयैषा धर्मतोद्विजा एवमुक्तस्तु भगवान् वसिष्ठो मुनिसत्तमः सान्त्रेण धर्मात्मा प्रत्युवाच महीपतिं अहं च सहस्रेण नापि शतकोटिर्दैवास्यामि शबलां राशिभिरजतस्य वा प्रत्यागमहेयं मत्सकाशादिर्नमः शाश्वती शबलामह्यं कीर्तिरात्मवतो यथा अस्यां भव्यं च कव्यं च प्राणयात्रा तथैव च आयत्तमग्निहोत्रं च बलिर्होमस्तथैव च स्वाहाकारो षट्कारो विद्याश्च विविधास्तथा तत्र राजर्षे सर्वमेतन्न संशयः सर्वस्वमेतत् सत्येन मदुष्टिकरी सदा कारणे बहुभिराजन्नदास्येष बलां तदा वसिष्ठेन मुक्तस्तु विश्वामित्रो ब्रवीत्ततः सर्वपत्यर्थं वाक्यं वाक्यविशारदः हिरण्यकक्षाग्रेवेयान् सुवर्णान् कुशभूषितान् पुण्यरांस्तेऽहं सहस्राणि चतुर्दश हिरण्यानां रथानां ते श्वेताश्वानां चतुर्युजान्यष्टो किङ्किणीकविभूषिताः प्रजानां देशजातानां कुलजानां महोजसा सहस्रमेकं दश च ददामि तव सुव्रता नानावर्णविभक्तानां वयस्थानां तथैव च एकाङ्गवाङ्कोटिशबलादीयतां मम यावदिच्छसि रत्नं वा हिरण्यं वा द्विजोत्तमा दास्यामि ते सर्वं शबलादीयतां मम एवमुक्तस्तु भगवान् विश्वामित्रेण धीमता दास्यामीति शबलां प्राह राजन् कथञ्चन एतदेव हि मे रत्नम् एतदेव हि मे धनम् एतदेव हि सर्वस्वमेतदेव हि जीवितं दर्शस्य च पौर्णमासस्य ज्ञाश्चैवाप्तदक्षिणा एतदेव हि मे राजन् विविधाश्च क्रियास्तथा मूलाः क्रियाः सर्वा मम राजन्न संशयः किं प्रलापेन न दास्ये कामदोहिनी श्रीमद् रामायणे बालकाण्डे त्रिपञ्चाशः सर्गः आपदापहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ओम श्रीराम जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संविदं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अथ चतुः पञ्चाशः सर्गः उपप्लवादि सृष्टिः ओम कामधेनुमसिष्ठोऽपि यदा न त्यजते मुनिः तदास्य शबलां रामविश्वामित्रो नकर्षता दीयमाना तु शबला रामराज्ञा महात्मना चिन्तयामास रुदन्ती शोककर्षिता परित्यक्ता वसिष्ठेन किमहं सुमहात्मना भगवतं संभक्तानुष्ठां त्यजति धार्मिकः सा चिन्तयित्वा तु विनिश्वस्य पुनः पुनः वेगेन पादमूलं महात्मनः स्थित्वा मेघदुन्दुभिराविणी किं परित्यक्ता त्वयाहं ब्रह्मणस्तुता यस्माद् राजभटा मामिनयन्ते त्वत्सकाशतः ब्रह्मर्षिणं वचनमब्रवीत् शोकसन्तप्तहृदयां ससारमिदुःखितानयते राजा बलान्मत्तो महाबलः क्षत्रियपृथिव्याः पतिरेव च शोहिनीसेना समाकीर्णा तेनासो बलवत्तरः वचनज्ञासा ब्रह्मर्षिमपि तप्रभम् ब्रह्मबलं दिव्यं क्षत्रात्तु बलवत्तरम् विश्वामित्रो महावीर्यस्तेजस्तवदुरासदम् तर्पबलं यत्तन्नाशयामि दुरात्मनः तदोवाच विश्वामित्रस्य पश्यतः विश्वार्थेनाक्रम्य कौशिकः
दर्शयामास शस्त्रैरुच्चावचैरपि विश्वामित्रार्जितान् दृष्ट्वा पप्लवान् शतधस्तदा भूय एवासृजद्घोरान् छकान् तैरासीत् संवृता प्रभावीर्यैर्महावीर्यैर्हेम किञ्जलजसन्निभैः तीक्ष्णासि पट्टिस्थलैर्हेमवर्णाम्बरासु निर्वर्णाम्बरावृतैः तद्बलं सर्वं प्रदीप्तैरिव पावकैः यवनकाम्भोजाः पप्लवाश्चाकुलीकृताः रामायणे बालकाण्डे चतुःपञ्चाशत् सर्गः ॐ आपदापहर्तारं दातारं सर्वसम्पदां श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय जय राम स्वाहा श्रीरामायणं नमः पवित्रं पापं पुण्यं वेदैषु संयुतं यत्पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द ॐ अथ पञ्चपञ्चाशत् सर्गः विश्वामित्रधनुर्वेदाधिगमः ॐ ततस्तानाकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहिताः तस्याहं भारवोत्सृष्टा काम्भोजारविसन्निभा सम्भूतापराशस्त्रपाणयः योनिदेशाच्च यवनाश्चक्रदेशाच्च निषोदितं सैन्यं विश्वामित्रस्य तत्क्षणात् निषोदितं सैन्यं वसिष्ठेन महात्मना अभ्यधावत्सु संक्रुद्धं वसिष्ठं जपतां वरं सर्वान् ददाह भगवान् ऋषिः वसिष्ठेन महात्मना विनाशितान् पुत्रान् बलञ्च सुमहायुषाः चिन्तया विष्टो विश्वामित्रो भवत्तदा समुद्रैव निर्वेगो भग्नदंष्ट्रैवोरगः दीनो लोनवृक्षैवद्विजः समुद्रमेकं राज्याय पालयेति नियुज्य च भवत्पार्श्वं किन्नरोरगसेवितं केनचित् पथकालेन देवेशो वृषभध्वजः तस्तु देवेन विश्वामित्रो महातपाः धनुर्वेदो ममानघः देवेषु शास्त्राणि दानवेषु महर्षिषु प्रसादात् भवतु देवदेव ममे प्राप्य शास्त्राणि राजर्षिर्विश्वामित्रो महाबलः वर्धमानो वीर्येण समुद्रैव पर्वसु लोकत्वाश्रमपदं मुवोचास्त्राणि पार्थिवः सर्वं निर्दग्धं चास्त्रतेजसा दीयमाणमस्त्रन्तन् विश्वामित्रस्य धीमतः वसिष्ठस्य च ये शिष्यास्तथैव मृगपक्षिणः नानादिभ्यः सहस्रशः वसिष्ठस्याश्रमपदं शून्यमासीन् महात्मनः मुहूर्तमिव निःशब्दमासीत् गिरिणसन्निभम् ततो वै वसिष्ठस्य माभीष्टेति मुहुर्मुहुः वसिष्ठो जपताम्बरः आश्रमञ्चर संवृद्धं यद्विनाशितमानसी तस्मात् न भविष्यसि इत्युक्त्वा परमक्रुद्धो दण्डमुद्यम्य सत्वरः बालकाण्डे पञ्चपञ्चाशत् सर्गः आपदापहर्तारं दातारं सर्वसम्पदां श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापं पुण्यं वेदैषु संवृतं पठेत् रामचरितं सर्वपापैः प्रमुच्यते रमण गोविन्द गोविन्द पञ्चाशत् सर्गः ब्रह्मतेजोबलम् ॐ एव उक्तोपसिष्ठेन विश्वामित्रो महाबलः क्षत्रबन्धोऽस्थितोऽस्म्येष यद्बलं तस्यास्त्रङ्गाधिपुत्रस्य घोरमाग्नेयमुद्यतम् इंद्रं पाशुपतं तथा मोहनं चैव गान्धर्वं स्थापनं तथा जुरुम्भणमादनं चैव सन्तापनविलापने शोषणं दारणं चैव वज्रवस्त्रं सुदुर्जयं ब्रह्मपाशं कालपाशं वारुणं पाशमेव च यागास्त्रं च दयितं शुष्कार्द्रे अशनीतुभे यागास्त्रमस्त्रं तथैव च धर्मचक्रं कालचक्रं विष्णुचक्रं तथैव च आयव्यमतनं चैव अस्त्रं शक्तिद्वयं च निक्षेपकं कालं मुसलं तथा विद्याधर्महास्त्रं च कालास्त्रं तथा
दारुणं शोरवस्त्रं घोरं च कापालपथकङ्कणम् एतान्यस्त्राणि क्षेत्र सर्वाणि वसिष्ठे देवतां श्रेष्ठे तदद्भुतमिवा भवत् सर्वाणि दण्डेन ग्रसते ब्रह्मणः सुतः तेषु शान्तेषु ब्रह्मा संक्षिप्तवान् गाधिनन्दनः देवशेषसम्भ्रान्ता गन्धर्वा समहोरगालोक्यमासीत् सन्त्रस्तं ब्रह्मास्त्रे समुदीरिते तदप्यस्त्रं महाघोरं ब्राह्मं ब्राह्मेण तेजसा वसिष्ठो ग्रसते सर्वं ब्रह्मदण्डेन राघवः ब्रह्मास्त्रं ग्रसमानस्य वसिष्ठस्य महात्मनः त्रैलोक्यमोहनं रौद्रं रूपमासीत् सुदारुणं लोकभूपेषु सर्वेषु वसिष्ठस्य महात्मनः चैव निष्पेतुर्ग्नेर्धूमाकुलार्थात् ब्रह्मदण्डश्च वसिष्ठस्य करोत्यतः स्तुवन्मुनिगणा वसिष्ठं जपतां वरं मेयते परं ब्रह्मं तेजोधारे तेजसा तस्मै ब्रह्मन् विश्वामित्रो महाबलः जपतां श्रेष्ठलोकाः सन्तु गतव्यथा महादेवाश्रमं चक्रे महातपाः विश्वामित्रोऽपि निकृतो निष्पस्येदमब्रवीत् बलं क्षत्रियबलं ब्रह्मतेजो बलं बलम् एकेन ब्रह्मदण्डेन सर्वास्त्राणि हितानि मे तदेतत् समवेक्ष्याहं प्रसन्नेन्द्रियमानसः समास्थास्ये यद्वै ब्रह्मत्वकारकम् श्रीमद् रामायणे बालकाण्डे 50 सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां श्रीरामं भूजो भूजो नमाम्यहम् ॐ श्रीराम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अथ 57 सर्गः त्रिशङ्कुजाजन प्रार्थना ओम तत्संतप्त हृदय स्मरन् निग्रहमात्मनः विश्वस्य कृतवैरो महात्मनः दक्षिणादिशं गत्वा महिष्या सह राघवः तापपरमं घोरं विश्वामित्रो महातपः प्रबलाश्नोदान्तश्च चारसु महत्तपः जग्ने पुरास्वत्यधर्मपरायणः अविशिष्टो दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु ब्रह्मा लोकपितामहः ब्रह्मेन् मधुरं वाक्यं विश्वामित्रं तपोधनं चिताराजर्षि लोकास्ते तपसा कुशिकात्मजा तपसात्पान्तु राजर्षिरिति विद्महे जगाम सह दैवतैः विष्णुं ब्रह्मलोकं लोकानां परमेश्वरः विश्वामित्रोदच्छ्रुत्वा हर्या किञ्चिदवाङ्मुखः मुखेन महताविष्टः समन्युब्रवीत् तपश्च सुमहत्तप्तं राजर्षिरिति मां विदुः देवाः सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् इति निश्चित्य मनसा भूय एव महातपः एतस्मिन्नेव काले सत्यवादी जितेन्द्रियः विख्यात इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघवः क्षेयं स्वशरीरेण देवानां परमाङ्गतिं वसिष्ठं समाहूय कथयामास चिन्तितं शक्यमिति चाप्युक्तो वसिष्ठेन महात्मना व्याख्यातो वसिष्ठेन स ययौ दक्षिणान् दिशं तत्कर्मसिद्ध्यर्थं पुत्रांस्तस्य गतो नृपः दीर्घतपसस्तपो यत्र हि ते शशकुसुमहातेजाः शतं परमभास्वरं वसिष्ठपुत्रान् दृशे तप्यमानान् यशस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोस्वाभिवाद्यान् पूर्व्येण हर्या किञ्चिदवाङ्मुखः महाभागान् सर्वानेव कृताञ्जलिः शरणमः प्रपद्येऽहं शरण्यान् शरणागतः व्याख्यातोऽस्मि भद्रं ते वसिष्ठेन महात्मना विष्णुकामो महायज्ञं तदनुज्ञातुमर्हतः गुरुपुत्राणहं सर्वान् नमस्कृत्य प्रसादये याचे ब्राह्मणां तपसि स्थिताः भवन्तसिद्ध्यर्थं याजयन्तु समाहिताः शरीरो यथाहंभिदेव लोकमवाप्नुयात् व्याख्यातो वसिष्ठेन गतिमन्यां तपोधना गुरुपुत्रान् कृते सर्वान् पश्यामि काञ्चन स्वागुणामि सर्वेषां पुरोधाः परमागतिः स्वादनन्तरं सर्वे भवन्तो दैवतमः श्रीमद्रामायणे बालकाण्डे 57 सर्गः आपदापहर्तारं दातारं सर्वसम्पदां श्रीराम भूयो भूयो नमाम्यहम् ओम श्रीराम जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द 58 सर्गः त्रिशङ्कुशापः ओम ततस्त्रिशङ्कोर्वचनं श्रुत्वा क्रोधसमन्वितं व्याख्यातो हि दुर्बुद्धे गुरुणा सत्यवादिना स्वागुणां हि सर्वेषां पुरोधाः परमागतिः शक्यमिति चोवाच वसिष्ठो भगवान् श्रीस्वं नरश्रेष्ठगम्यतां स्वपरम्परः भगवान् च तत्कर्तुं तस्य शक्ष्यामहे कथम्
महाक्रोधपर्याकुलाक्षरम् राजा पुनरेवैतानिदं वचनमब्रवीत् प्रत्याख्यातोऽस्मि गुरुणागुरुपुत्रैस्तथैव याङ्गतिं गमिष्यामि स्वस्ति वोस्तुपोधना श्रुत्रास्तु तच्छ्रुत्वा वाक्यं घोराभिसंहितम् परमसङ्क्रुद्धाश्चण्डालत्वं गमिष्यसि एवमुक्त्वा महात्मानो विभुषुस्ते स्वमाश्रमम् रात्र्यां व्यतीतायां राजा चण्डालतां गतः नीलवस्त्रधरो नीलः पुरुषोध्वजमूर्ध्वजः आजसाभरणो भवत् दृष्ट्वा मन्त्रिणः सर्वे त्यक्त्वा चण्डालरूपिणम् सहिता रामपौराये स्यानुगामिनः एको हि राजा काकुत्स्थजगाम परमात्मवान् दिवारात्रं विश्वामित्रं तपोधनं विश्वामित्रं दृष्ट्वा राजानं विफलीकृतं चण्डालरूपिणं राममुनिः कारुण्यमागतः कारुण्यात् स महातेजा वाक्यं परमधार्मिकः जगादभद्रन्ते राजानं घोररूपिणं विनागमनकार्यन्ते अयोध्याधिपति शापात् चण्डालतां गतः वाक्यमाकर्ण्य राजा चण्डालतां गतः प्राञ्जलिर्वाक्यं वाक्यज्ञो वाक्यकोविदं प्रत्याख्यातोऽस्मि गुरुणागुरुपुत्रैस्तथैव प्राप्यैव तं कामं मया प्राप्तो विपर्ययः शरीरो दिवञ्यायामिति मे संयदर्शनम् मया चेष्टं क्रतुशतं तच्च नाप्यते फलम् अनृतं नोक्तपूर्वं मे न शपक्षे कदाचन शेष्वपि तत् सौम्यक्षत्रधर्मेण ते शपे बहुविधेरिष्टं प्रजाधर्मेण पालिता महात्मानः शीलवृत्तेन तोषिताः गच्छन्ति गुरवो मुनिपुङ्गवा दैवेनाक्रम्यते सर्वं दैवं हि परमागतिः परमार्थस्य प्रसादमभिकाङ्क्षतः कर्तुमर्हसि भद्रं ते दैवोपहतकर्मणः दैवं पुरुषकारेण निवर्तयितुमर्हसि श्रीमद्रामायणे बालकाण्डे 58 सर्गः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीराम जय राम जय जय राम स्वाहा श्रीरामाय नमः पवित्रं पापकं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रामायण गोविन्द गोविन्द अथ 59तमः सर्गः ओम वासिष्ठशापः ओम उक्तवाक्यं तु राजानं कृपया कुशिकात्मजः ब्रवीमधुरं वाक्यं साक्षात् चण्डालरूपिणम् ऐक्ष्वाकस्वागतं ते सुजानाभित्वां सुधार्मिकं शरणे भविष्यामि आमन्त्रये सर्वान् महर्षीन् पुण्यकर्मणः पुरुषापकं रूपं यदिदं त्वयि वर्तते अनेन सह रूपेण सशरीरो गमिष्यसि हस्तप्राप्तमहं मन्ये स्वर्गं तव नराधिपः कौशिकमागम्य शरण्यं शरणागतः एवं उक्त्वा महातेजाः पुत्रान् परमधार्मिकाः सर्वान् शिष्यान् समाहूय वाक्यमेतदुवाचः शिष्यहृदश्चैव सर्वविदस्सु बहुश्रुता सर्वमखिलेनोक्तं ममाख्येयमनादृतम् आजपुरथदेशेभ्यः सर्वेभ्यो ब्रह्मवादिनः ऊचुश्चवचं सर्वे सर्वेषां ब्रह्मवादिनः सर्वदेशेषु चागच्छन् वर्जयित्वा महोदयं वसिष्ठं दच्छतं सर्वं क्रोधपर्याकुलाक्षरम् वचनं सर्वं शृणुत्वं मुनिपुङ्गवा क्षत्रियो याजको यस्य चण्डालस्य विशेषतः सदसि भोक्तारो हविष्यस्य सर्वशयः महात्मानो भुक्त्वा चण्डालभोजनं स्वर्गं गमिष्यन्ति विश्वामित्रेण पालिताः सर्वे ते समहोदयाः संरक्तनेन सरोषधमब्रवीत् मान्तप उग्रं समास्थितम् अस्मि भूता दुरात्मानो भविष्यन्ति न संशयः कालपाशेन नीता वैवस्वतक्षयम् सप्तजातिशताज्ञेव प्रतपः सर्वशः मां सनेताहारा पुष्टिकानाम निर्घृणाश्च विरूपाश्च लोकाननुचरन्ति च महोदयश्च दुर्बुद्धिर्मादुष्यम् यदूषयत् दूषितः सर्वलोकेषु गमिष्यति प्राणातिपातनिरतो निर्नक्रोशताङ्गतः दीर्घकालं मम क्रोधात् दुर्गतिं वर्तयिष्यति एतावदुक्तार्चनं विश्वामित्रो महातपः महातेजा ऋषि मध्ये महामुनिः श्रीमद्रामायणे बालकाण्डे 59तमः सर्गः आपदापहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ओम श्रीराम जय राम स्वाहा पवित्रं पापकं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते
विश्वामित्रमारमण गोविन्द गोविन्द अथ षष्टितपः सर्गः त्रिशङ्कस्वर्गः ॐ तपोवनहतान् कृत्वा वासिष्ठान् समहोदया श्रीमते महादेव्या विश्वामित्रोऽभ्यभाषत विश्वाबुधायास्त्रिशङ्कुरिति विश्रुतः वाञ्चैव शरणं गतः स्वेनानेन शरीरेण देवलोकजिगीषया शरीरेण स्वर्गलोकं गमिष्यति तथा प्रवर्त्यतां यज्ञो भवद्भिश्चमया सह श्रुत्वा सर्व एव महर्षयः ऊचस्समेत्य सहिता धर्मज्ञा धर्मसंहितम् अयं यदा वचनं सम्यगे तत्कार्यं न संशयः कल्पो हि भगवान् शापं दास्यति रोषितः तस्मात् प्रवर्त्यतां यज्ञस्य शरीरो यथा दिवं तथा प्रवर्त्यतां यज्ञः सर्वे समधितिष्ठता याजकश्च महातेजा विश्वामित्रो भवत्कृतो ऋग्विजश्चानुपूर्व्येण मन्त्रवन् मन्त्रको विदा सर्वाणि कार्याणि यथा कल्पं यथा विधिः कालेन महता विश्वामित्रो महातपः चकारावाहनं तत्र भागार्थं सर्वदेवता भागमस्तदा भूता भागार्थं सर्वदेवता समाविष्टो विश्वामित्रो महामुनिः तपसो वीर्यं स्वार्जितस्य नरेश्वरा शरीरेण नयामि स्वर्गमोजसा विश्रामं स्वशरीरेण दिवं गच्छनदाधिपा राजन् स्वतेजसा तस्य सशरीरो दिवं व्रजा तस्मिन् सशरीरो नरेश्वरः दिवं जगामकाकुत्सफलीनां पश्यतां तदा देवलोकं गतं दृष्ट्वा त्रिशङ्कुं पाकशासनः सर्वैः सुरगणैरिदं वचनमब्रवीत् गच्छभूयस्तन्नासि स्वर्गकृतालयः पुरुषापहतो मूढपतभूमिपवाक्षिराः महेन्द्रेण त्रिशङ्कुरपतत् पुनः विश्वासमानस्राहीति विश्वामित्रं तपोधनं तच्छ्रुत्वा वदन्तस्य क्रोशमानस्य कौशिकः आहारयत्येवं तिष्ठति चाब्रवीत् तेजस्वी प्रजापतिरापरः रक्षणमार्गस्थान् सप्तर्षीन् अपरान् पुनः नक्षत्रमालामपरान् सजत्क्रोधमूर्छितः दक्षिणान् दिशमास्थाय मुनिमध्ये महातपाः नक्षत्रवंशं च क्रोधेन कलुषीकृतः निमित्रं करिष्यामि लोको वा स्यादनिन्द्रिकाः क्रोधात् सृष्टुं समूलचक्रमे परमसम्भ्रान्ताः सर्षिसङ्घाः सुरासुराः महात्मानमूर्तुस्सानुनयं वचः अयं राजा महाभागगुरुशापपरीक्षितः शरीरोजमं यातुं नार्हत्येव तपोधनम् तेषां तद्वचनं श्रुत्वा देवानां मुनिपुङ्गवः महद्वाक्यं कौशिकः सर्वदेवता सशरीरस्य भद्रं वस्त्रिशङ्कोरस्य भूपते अमृतं कर्तुमुत्सहे स्वर्गोऽस्तु सशरीरस्य त्रिशङ्कोरस्य शाश्वतः सर्वाणि मामकानि यावल्लोकाधरिष्यन्ति तिष्ठन्त्वेतानि सर्वशः सर्वे तदनुज्ञातुमर्हथा मुक्तासुराः सर्वे प्रत्योचमुनिपुङ्गवम् एवं भवतु भद्रं ते तिष्ठन्त्वेतानि सर्वशः गणेतान्यनेकानि वैश्वानरतथात् बहिः श्रेष्ठतेषु ज्योतिषजातफलान् अवाक्षिरास्त्रिशङ्कुश्च तिष्ठत्वमरसन्निभः यास्यन्ति चैतानि ज्योतिषजुपसत्तमम् कृतार्थं कीर्तमन्तं च स्वर्गलोकं गतं तथा सावित्रस्तु धर्मात्मा सर्वदेवैरुष्टुतः ऋषिमध्ये महातेजा बाढमित्येव देवता महात्मानो मुनयस्तपोधनः यथा गतं सर्वे यज्ञस्यान्ते नरोत्तमा श्रीमद्रामायणे बालकाण्डे षष्टितमः सर्गः आपदामपहर्तारं सर्वसम्पदां श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैषु संविदं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अथ एकषष्टितपः सर्गः शनक्षेपविक्रयः ॐ विश्वामित्रो महात्माथ प्रस्थितान् प्रेक्ष्यतान् ऋषीन् विविन्दर्शार्दूल सर्वांस्तान् वनवासिनः महान् विघ्नः प्रवृत्तो दक्षिणास्थितो दिशं शमन्यां प्रपत्स्यामस्तत्र तप्स्यामहे तपः पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामो वरं बध्ये तपोवनम् एवं त्वा महातेजाः पुष्करेषु महामुनिः एतस्मिन्नेव काले तु अयोध्याधिपतिनृपः ख्यातो यष्टुं समुपचक्रमे तस्य वै यजमानस्य पशुमिन्द्रो जहारः शरद्यहृतो राजन् प्रणष्टस्तवदुर्नया प्रायश्चित्तं महध्ये तन्नरं वा पुरुषर्षभा शीघ्रं यावत् कर्म प्रवर्तते श्रुत्वा स राजा पुरुषर्षभा नगराणि वनानि च सपुत्रसहितं तात सभाहि ज्येष्ठाः पितृषु वल्लभाः तवाके मनो तस्मिन् मुनिपत्न्यां तथैव च
स्वयं राम मध्यमो वाक्यमब्रवीत् ज्येष्ठमविक्रेयं माता चाह कनीयसं विक्रीतं मध्यमं मन्ये राजन् पुत्रं न यस्वमा राजा महान् रामवाक्यान्ते ब्रह्मवादिनः हिरण्यस्य स्वर्णस्य कोटिभिर्नराशिभिः सहस्रेण शरशेफं नरेश्वरः परमप्रीतो जगामधुनन्दनः राजर्षि रथमारोप्य सत्वरः महातेजा जगामाशु महायशः रामायणे बालकाण्डे एकषष्टितमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः पवित्रं पापखं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द अथ द्विषष्टितमः सर्गः अम्बरीषयज्ञः पुष्करे राजा मध्याह्ने रघुनन्दनस्य विश्वमाणस्य शरशेफो महायशाः क्षेत्रमागम्य विश्वामित्रं दर्शसः सार्धं मातुलं परमातुलः कृष्णया च श्रमेण च वाक्ये पुनैराशुवाक्यं चेदमुवाचः पिता ज्ञातयो बान्धवाः कुतः राघवरहसि मां सौम्य धर्मेण मुनिपुङ्गवा भ्राता त्वं हि मुनिश्रेष्ठः सर्वेषां त्वं हि पावनः राजा च कृतकार्यस्यादः दीर्घायुरव्ययः सर्वं लोकमुपश्नीयान् तपस्यामानुत्तमम् मेनाथोऽख्यनाथस्य भवभव्येन चेतसा धर्मात्मं स्त्रातुमर्हसि किल्बिषा यस्य कथनं श्रुत्वा विश्वामित्रो महातपाः यत्कृते पितरः पुत्राञ्जनयन्ति शुभार्थिनः अयं मुनिस्तो बालो मत्तः शरणमिच्छति जीवमात्रेण प्रियं कुरुत पुत्रः सर्वे श्रुतकर्माणः सर्वे धर्मपरायणाः शरशेफो यज्ञश्चाभिघ्नितो भवेत् चापि कृतं वचनं श्रुत्वा मधुष्यन्दादयः सुताः सैन्यसुतं विभो येषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः साधसमिदं प्रोक्तं धर्मादपि विगर्हितम् अतिक्रमितं दारुणं रोमहर्षणं भोजनः सर्वे वासिष्ठा इव जातिषु वर्षसहस्रं तु पृथिव्यामनुवत्स्यथ शापसमायुक्तान् पुत्रान् मुनिवरस्तदा पवित्रशासीरासक्तो रक्तमाल्यानुलेपिनः शीघ्रं गच्छावहे वाक्यवृषपुत्रस्य श्रुत्वा हर्षसमुत्सुकः राजा पवित्रकृतलक्षणं कृत्वा यूपेतं सम्बन्धये समर्थो वाग्भिरज्ञाभिर्वितुष्टावैसुरो प्रीतसहस्राक्षो रहस्यस्तुतितर्हितः प्राणादाक्षेभाय राघव राजानश्रेष्ठ यज्ञस्यान्तमवाप्तवान् बहुगुणं रामसहस्राक्षप्रसादजं विश्वामित्रोऽपि धर्मात्मा भूयस्तेवे महातपाः श्रीमद्रामायणे बालकाण्डे द्विषष्टितमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः इदं पवित्रं पापघ्नं पुण्यं वेदैषु संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अथ मेनका निर्वासः ॐ पूर्णे वर्षसहस्रे तु व्रतस्नातुं सुमहामुनिम् सुमहातेजा ब्रह्मासुरुचिरं वचः देवेशस्त्रिदमं पुनरभ्यगायेन महता मेनका परमाप्सरा दर्शमहातेजा मेनकां कुशिकात्मजः पुष्पागन्धर्पवशगो मुनिस्तामितमब्रवीत् भद्रन्ते मदनेन सुमोहितम् स्यां सन्ध्यां वर्षाणि पञ्च च राघवा तस्मिन् विश्वामित्रो महामुनिः बुद्धिर्मुनेः समुत्पन्ना सामर्षा रघुनन्दना होरात्रापदेशेन गताः संवत्सरादुषा मोहाभिभूतस्य विघ्नोऽयं प्रत्युपस्थितः पश्चात्
तापेन दुःखितः गीतामसरसंदुष्टा वैपन्तीं पतञ्जलिं स्थितः मेघां मधुरैर्वाक्यैर्विसृज्य कुशात्मजः उत्तरपर्वतं राम विश्वामित्रो जगामः सर्वानैष्ठिकीं बुद्धिं तप्तु कामो महातपः कौशिकीर्मासाद्य तपस्तेपे सुदारुणस्य वर्षसहस्राणि घोरं तप उपासतः उत्तरे पर्वते रामदेवतानामभूद्भयाम् आमन्त्रयन् समागम्य सर्वे सर्षिगणासुराः हर्षशब्दं लभतां स्वाध्यायं देवतानां च श्रुत्वा सर्वलोकपितामहः ब्रवीन् मधुरं वाक्यं विश्वामित्रं तपोधनः हर्षे स्वागतं वत्स तपसोऽग्रेण तोषितः महत्त्वं मुख्यत्वं ददामि तव सुप्रता ब्रह्मणः च श्रुत्वा सर्वलोकेश्वरस्यः अभिषण्णो न सन्तुष्टो विश्वामित्रस्तपोधनः अञ्जलिः प्रणतो भूत्वा सर्वलोकपितामहं प्रत्यवाचतो वाचं विश्वामित्रो महामुनिः हर्षशब्दमतलं स्वार्जितैः कर्मभिः शुभैः इति मे भगवानः ततोऽहं जितेन्द्रियः ततो ब्रह्मा तावत् पञ्चितेन्द्रियः यतः स्वनिशार्दोल इत्युक्त्वा त्रिदिवं गतः प्रस्थितेषु देवेषु विश्वामित्रो महामुनिः ऊर्ध्वबाहुनिरालम्बो वायुभक्षस्तपश्चरन् हरणे पञ्चतपः भूत्वा वृषास्वाकाशसंश्रयः शिशिरे सलिलस्थायी रात्र्यः नितपोधनः एवं वर्षसहस्रं हि तपोघोरमुपागमत् तस्मिन् सन्तप्यमाने तु विश्वामित्रे महामुने सम्भ्रमस्वहानासीत् सुराणां वासवस्य च उवाचात्महितं वाक्यमहितं कौशिकस्य च श्रीमद्रामायणे बालकाण्डे त्रिषष्टितमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः इदं पवित्रं पापं पुण्यं वेदेषु संविदं यः पठेत् रामचरितमसभापि प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अथ चतुष्षष्टितमः सर्गः रम्भाशापः ॐ सुरकार्यमिदं ब्रह्मे कर्तव्यं सुमहत्वया कौशिकस्येह काममोहसमन्वितं सहस्राक्षेण धीमता प्राञ्जलिर्भूत्वा प्रत्युवाच सुरेश्वरम् अयं सर्वते घोरो विश्वामित्रो महामुनिः रक्ष्यते घोरमिदेव संशयः तो हि मे भयं देव प्रसादं कर्तुमर्हसि तस्या रामरम्भया भीतया तया आबुवाच सहस्राक्षो वेपमानां कृताञ्जलिं भद्रते गुरुष्मशासनं कोकिलो हृदयाग्राहि माधवेर्चिरद्रुमे स्थास्यामि तव पार्श्वतः रूपं बहुगुणं कृत्वा परमभास्वरं श्रुत्वा वचनन्तस्य कृत्वा रूपमनुत्तमं लोभयामास ललिता विश्वामित्रं शुचिस्मिता कोकिलस्य सुश्राववल्गुव्याहरस्वं सम्प्रहृष्टेन मशा तव एनामुदैक्षता च शब्देन गीतेन प्रतिमेन च रचनेन च रम्भाया मुनिस्सन्देहमागतः सहस्राक्षस्य तत्कर्म विज्ञाय मुनिपुङ्गवः क्रोधसमाविष्टस्य शापकुशकात्मजः लोभयसेर्भे कामक्रोधयेषु दशवसहस्राणि शैली स्थास्यति दुर्भगे ब्राह्मणः सुमहातेजास्तपोपरसमन्वितः धर्षदभे त्वामक्रोधकलुषीकृता एवं त्वामहातेजा विश्वामित्रो महामुनिः शक्नुधारयितुं तस्य भावेन महदारम्भाशैली तदा भवत् कोपेन स महातेजास्तपोपहरणे कृते लेभे शान्तिमात्मनः भोवास्य मनश्चिन्ता तपोपहरणे कृते क्रोधं गमिष्यामि न च वक्ष्ये कथञ्चन समानोच्छ्वसिष्यामि संवत्सरशतान्यपि अहं विशोषयिष्यामि ह्यात्मानं विजितेन्द्रियः तावद्यावद्धि मे प्राप्तं ब्राह्मण्यं तपसार्जितम् अनुच्छ्वसन्न भुञ्जानस्ति स्थेयं शाश्वती महिमे तप्यमानस्य क्षयं यास्यन्ति मूर्तयः एवं सहस्रस्य दीक्षां स मुनिपुङ्गवः प्रतिमां लोके प्रतिज्ञां रघुनन्दनाय श्रीमद्रामायणे बालकाण्डे चतुष्षष्टितमः सर्गः आपदापहर्तारं दातारं सर्वसम्पदा रामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः इदं पवित्रं पापं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अथ पञ्चषष्टितमः सर्गः ब्रह्मर्षित्वप्राप्तिः ॐ अथ हैमवतीं रामदिशं त्यक्त्वा महामुनिः पूर्वादिशमनुप्राप्य तपस्तेपे सुदारुणम् मौनवर्षसहस्रस्य कृत्वा व्रतमनुत्तमं चकाराप्रतिमं रामतपः परमदुष्करम् पूर्णे वर्षसहस्रे काष्ठभूतं महामुनिं विघ्नेर्बहुभिराधूतं क्रोधोऽनान्तरमाविशत् निश्चयं रामतपातिष्ठदव्ययं दशवसहस्रस्य प्रते पूर्णे महावतः भोक्तुमारब्धवासनां संस्कृतिकाले रघूत्तमा इन्द्रोद्विजातिर्भूत्वा तं सिद्धमन्नमयाचत तस्मै दत्त्वा तदा सिद्धं सर्वं विप्राय निश्चितः विशेषितेऽन्ये भगवान् भुक्त्वैव तमहातपः किञ्चिदवदद्विप्रं मौनव्रतपथा स्थितः वर्षसहस्रं वै मोच्छ्वसन् मुनिपुङ्गवः स्याच्छ्वसमानस्य मूर्ध्नि धूमो व्यजा
लोक्यं येन सम्भ्रान्तमादीपितमिवाभवत् देवाः गन्धर्वाः पन्नगासुरराक्षसाः तेजसा तस्य तपसा नरस्मयः अश्वलोपहताः सर्वे पितामहथा ब्रुवन्तः बहुभिः कारणैर्देव विश्वामित्रो महामुनिः लोभितक्रोधितश्रीतपसा चाभिवर्धते यस्य वृजनं किञ्चित् दृश्यते सूक्ष्ममप्यथा यदित्पस्य मनसा यदभीप्सितं विनाशेति त्रैलोक्यं तपसा सचराचरं व्याकुलाष्टदिशः सर्वा न किञ्चित् प्रकाशते सागराः क्षुभिताः सर्वे विशीर्यन्ते च पर्वताः प्रकम्पे च पृथिवी वायुर्वादिभुषाकुलः ब्रह्मन्न प्रतिजानीमो नास्तिको जगते जनः सम्पूर्णमिव त्रैलोक्यं सम्प्रक्षुभितमानसं भास्करो निष्प्रभश्चैव महर्षेस्तस्य तेजसा बुद्धिं न कुरुते यावन्नाशे देव महामुनिः तावत्प्रसाद्यो भगवान् अग्निरूपो महाद्युतिः कालाग्निना यथा पूर्वं त्रैलोक्यं दह्यतेऽखिलं देवराज्यं चिकीर्षेत देवयामस्य जन्मतं तत्सर्गणाः सर्वे पितामह पुरोगमाः विश्वामित्रं महात्मानं वाक्यं मधुरमब्रुवन् महर्षे स्वागतं ते सुतपसास्म सुतोषिता ब्राह्मण्यं तपसोग्रेण प्राप्तवानसि कौशिका दीर्घमायुष्यते ब्रह्मन् ददामि समरुद्गुणः स्वस्ति प्राप्नुहि भद्रते गच्छ सौम्य यथा सुखम् पितामहवचः श्रुत्वा सर्वेषां च विभूषा प्रणाममुदिजो व्याजहार महामुनिः ब्राह्मण्यं यदि मे प्राप्तं दीर्घमायुस्तथैव च ओङ्कारश्च वषट्कारो वेदाश्च वरयन्तु माम् क्षत्रवेदविदां श्रेष्ठो ब्रह्मवेदविदामपि ब्रह्मपुत्रो वसिष्ठो मामेव मदतु देवताः यद्येवं परमः कामः कृतो यान्तु सुरर्षभाः प्रसादितो देवे वसिष्ठो जपतां वरः सख्यं चकार ब्रह्मर्षिरेवमस्ति चाब्रवीत् ब्रह्मर्षिस्तं स्नेहः सर्वं सम्पृच्छते विश्वामित्रो धर्मात्मा लब्ध्वा ब्राह्मण्यमुत्तमम् पूजयामास ब्रह्मर्षिं वसिष्ठं जपतां वरं कृतकामो महीं सर्वान् चचार तपसि स्थितः एवमेन ब्राह्मण्यं प्राप्तं राममहात्मना एष राममुनिश्रेष्ठ एष विग्रहवत्तपः एष धर्मः परो नित्यं वीर्यस्यैष परायणम् एवमुक्ता महातेजा विररामद्विजोत्तमः शारदवचः श्रुत्वा रामलक्ष्मणसमन्वितो जनकाप्राञ्जलिर्वाक्यमवाच कृष्णात्मजा अन्योऽस्मि अनुगृहीतोऽस्मि यस्य मे मुनिपुङ्गवा काकुत्सहितः प्राप्तवानसि धार्मिका आदितोऽहं मया ब्रह्मन् दर्शनेन महामुने बहुधा प्राप्तस्तव सन्दर्शनाय विस्तरेण च ते ब्रह्मन् कीर्त्यमानं महत्तपः मया महातेजो रामेण च महात्मना तस्मै प्राप्य च सदश्रुतास्ते बहवो गुणाः अप्रमेया तपस्तुभ्यमप्रमेयं च ते बलम् अप्रमेया गुणाश्चैव नित्यन्ते कुशितात्मजा वृत्तिराश्चर्यभूतानां कथानां नास्ति मे विभो उपकारो मुनिश्रेष्ठ लम्बते रविमण्डलम् स्वप्रभाते महातेजो द्रष्टुमर्हसि मां पुनः स्वागतं तवतां श्रेष्ठ मामनुज्ञातुमर्हसि एवमुक्तो मुनिवरः प्रश्य पुरुषर्षभम् विससज्जाशु जनकं प्रीतं प्रीतमनास्तदा एवमुक्तो मुनिश्रेष्ठं वैदेहो मिथिलाधिपः चकाराथ सोपाध्यायः सबान्धवः विश्वामित्रो धर्मात्मा सह रामः स लक्ष्मणः पूज्यमानो महर्षिभिः श्रीमद्रामायणे बालकाण्डे पञ्चषष्टितमः सर्गः अपलापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमामि श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द